अष्टविंशति दशकं 28 शक्ति अवमान दोषम्। हलाहलाख्या अनुसुरान् पुरातु निजघ्नतुर्विष्णुहरौ रणान्ते स्वेनैव वीर्येण जयोऽयमेवं तौ मोहितौ दर्पमवापतुश्च ततो विधिस्तौ तरुवद्विचेष्टौ तेजोविहीनावभिवीक्ष्य भीतः निमीलिताक्षः सकलं विचिन्त्य जानन् सुतान् दक्षमुखानुवाच पुत्रा हरिं पश्यत दुर्जटीं च यौनष्टशक्ति खलु शक्तिकोपात् ततो जगद्भारयुतोऽस्मि यूयं शक्तिं तपोभिः कुरुत प्रसन्नाम् शक्तिः प्रसादेन हि पूर्ववत्तौ स्यातां यशो वृद्धिरनेन वस्यात् शक्तिश्च यत्रावतरत्यमोघं एतत्कुलं याति कृतार्थताञ्च शक्तिः कटाक्षैर्जगतोऽस्तु भद्रम् एवं निशम्याशु हिमाद्रिमेत्य दक्षादयो ध्यानजपादिभिस्त्वाम् आराध्य भक्त्याब्धशतानि निन्युः दृष्टा पुरस्तैस्तु नुता त्वमाथ भीत्यालमार्थ्या च हितं ददामि गौरी च लक्ष्मीश्च ममैव शक्ति तेषां भवे प्राग्हरये च दत्ते तौ शक्तिसाहाय्यत एव दैत्यान् निजघ्नतुः सत्यमिदन्तु ताभ्यां हा विस्मृतं शक्त्यवमानदोषात् विनिष्टशक्ति खलु तावभूताम् तौ पूर्ववत्स्तामिह शक्तिरेका जायेत दक्षस्य कुले मदीया क्षीराब्धितोऽन्या च पुरारिराद्यां गृह्णान्तु पश्चादितरान् च विष्णुः सर्वे स्वशक्तिं परिपूज्य माया बीजादिमन्त्रान् विधिवज्जपन्तः विराट् स्वरूपं मम रूपमेतत् सच्चित् स्वरूपं च सदा स्मरेत् प्रयाततुष्टा जगतां शुभं स्यात् एवं त्वमाभाषतिरोदधात कारुण्यतस्ते गिरिशो हरेश्च शक्तावभूतां निजकर्म कर्तुम् मातः कटाक्षा मयि ते पतन्तु मामास्तु मे शक्त्यवमानपापं सर्वान् स्वधर्मान् करवाण्यभीतो भद्रं मम स्यात् सततं नमस्ते। ॐ श्रीमात्रे नमः।